श्रीपरमात्मने नमः। अथो सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य ययन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तं शृणु। सत्त्वानुरूपसर्वस्य श्रद्धा भवति भारत श्रद्धामयं पुरुषोऽजो यश्रद्धा स एव सः। ययन्ते सात्विका देवं यक्षरक्षंसि राजसः ऋतं भूतगणंस्तन्ये ययन्ते तामसा जनाः। अशास्त्रविहितं घोरं तपन्ते ये तपो जनाः दम्भाहंकारसंयुक्ता कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवन्तः शरीरस्थं तन्विन्धासुरनिश्चयन्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपोस्तथा दानं तेषां भेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनः रसस्निग्धा स्थिरारेद्य आहारः सात्विकः प्रियः। कटं लवणात्तुष्णं तीक्ष्णरुक्षविदाहिनः आहारः राजसो श्रेष्ठः दुःखशोकामयप्रदः। यातयामं गतरसं पूतिपूर्जसितं च यत् उच्छिष्टमपि च मेध्यं भोजनं तामसप्रियम्। अफलाकाङ्क्षिभिर्यज्ञविधिदृष्टः स युज्यते यष्टव्यमेवेति मानः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् ईयते भारतो श्रेष्ठ त्वं यज्ञं विद्धि राजसम्। विधिहीनमशिष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्रज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्त्वं प्रियहितं च यत् श्रद्धया भक्षणं चैव भङ्गमयं तप उच्यते। मनःप्रसादसौमत्वं मौनम् आत्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते। श्रद्धया परया तृप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। सत्कारो मानपुर्यार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। मूढग्राहेणात्मनो यद् पीडया क्रियते तपः परोषो दोषादनार्थं वा तत्तामसमुद्राहितम्। दातव्यमिति यद्दानं दीयतेनोपकारिणे
तद्ध्यानं सात्विकं स्मृतम् यत् पत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्ध्यानं राजसंस्मृतम् आदेशकाले यद्ध्यानं पात्रेभ्यश्च दीयते अशुद्धकृतमभङ्गात्मं ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदश्च यज्ञश्च विहितः पुरा तस्मादोमित्युद्राहित्य यज्ञदानतपः क्रियः पवर्तन्ते विधानोक्ता सत्वतं ब्रह्मवादिनम् तदित्तानाविसन्धाय फलं यज्ञतपः क्रियः दानक्रियाश्च विविधा क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्ते तद्प्रयुज्यते प्रशस्ते कर्मणि तथा सशब्दपार्थयुज्यते यज्ञतपोषि दाने च स्थितिसादिति चोच्यते कर्म चैव तदर्थीयं सदित्ते वा विधीयते अशुद्धायाहुतं दत्तं तपस्तप्त्रं कृतं च यत् असिद्धितुच्यते पार्थ न च त्वत्प्रीत्युनो इहो। ॐ श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे शुद्धत्रयविभागयोगः। ॐ नमो भगवते वासुदेवाय।